नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा मेल्पत्तूर् नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् प्रह्लाद चरितमिति त्रयोविंशतितम दशकात् समुद्धृतः चतुर्थः श्लोकः अहमत्र पठामि। तदोऽस्य प्रह्लादः समजनि सुतो गर्भवसतौ मुनिर्वीणापाणेः अधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम्। अथ श्लोकस्य पदच्छेदः ततः अस्य प्रह्लादः समजनि सुतः गर्भवसतौ मुनेः वीणापाणेः अधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुः अपि समेत्य त्वयि रतिं गतः त्वद्भक्तानां वरद परमोदाहरणताम्। अनन्तरम् अन्वयः ततः अस्य गर्भवसतौ वीणापाणेः मुनेः अधिगतभवद्भक्तिमहिमा प्रह्लादः सुतः समजनि स वै जात्या दैत्यः शिशुः अपि त्वयि रतिं समेत्य भो वरद त्वद्भक्तानां परमोदाहरणतां गतः। सारांशश्च भो वरदायक महाविष्णु अनन्तरं गर्भगृहे स्थितस्य अस्य हिरण्यकशिपोः नारदमहर्षिणा विष्णुभक्तिप्रभावेन उपदिष्टः प्रह्लादनाम सुतः अजायत। जन्मना असुरः अपि बालः सः कुमारः भवद्भक्तः भूत्वा भक्तानाम् उत्तमभक्तिरूपेण परिलसत् च। एषः एव श्लोकस्य आशयः। धन्यवादः।